ॐ श्रौत्रार्हन्ति चणैर्गुणैर्महर्षिभिर्हृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उणादिप्रकरणस्य प्रथमं पादं पठन्तः स्मः। प्रथमस्यास्य पादस्य 11 पाठः अस्माकं क्रमे गतपाठः प्रवृत्तः। अत्र सर्वादौ अस्माभिः सूत्रं पठितं ग्रसेराचा इति। तत्र ग्रस धातोः मन् प्रत्ययः भवति। धातोः अन्त्यवर्णस्य तत्र सकारस्य स्थाने आकारः इति आदेशः भवति। ग्रामः इति रूपं साधितं। ततः अविसिविसिषुषिभ्यः इति अग्रिमं सूत्रं वयं पठितवन्तः। तत्र अव्यादिभ्यः एतेभ्यः धातुभ्यः मन् प्रत्ययः भवति। तस्य च कित्वमत्र निपात्यते। तत्र ऊमं नगरम्, ऊमम् इति उदाहरणं, स्यूमः रश्म्यर्थे उदाहरणं, सिमः सर्वार्थे च उदाहरणं, शुष्मम् इति अग्निसमीरयोः अर्थयोः उदाहरणं साधितं। ततः ईषि युधीन्धि दसि स्याधुसुभ्यो मक् इति अग्रिमं सूत्रं पठितं। तत्र इष्यादिभ्यः एभ्यः धातुभ्यः मक् इति प्रत्ययः भवति। इष्मः दीर्घपाठे ईष्मः इत्यपि श्रूयते। युध्मः, इध्मः, दस्मः, श्यामः, धूमः, सूमः, बाहुलकात् ईर्मम् अर्थात् व्रणः इत्यपि भवति इति एतानि उदाहरणानि अस्माभिः दृष्टानि। ततः युजिरुचितिजां कुश्च इति सूत्रम् अस्माभिः पठितं। युज्यादिभ्यः धातुभ्यः मक् इति प्रत्ययः भवति। चवर्गस्य येषां धातोः चवर्गस्य कुत्वादेशोऽपि भवति, कुत्वमपि भवति। तत्र युग्मं, रुक्मं, तिग्मम् इति इमानि उदाहरणानि क्रमशः दृष्टानि। ततः हन्तेर्हि च इति अग्रिमं सूत्रं पठितं। हन् धातोः तत्र मक् इति प्रत्ययः भवति। धातोः स्थाने हि इति च आदेशः भवति। हिमम् इति तत्र प्रयोगः साधितः। ततः भियशृग्वा इति अग्रिमम् उदाहरणं दृष्टम्। तत्र ईभि भये इत्यस्मात् धातोः तत्र मक् इति प्रत्ययः भवति। विकल्पेन शुगागमश्च भवति। भीमः, भीष्मः इति रूपद्वयं तत्र अस्माभिः पठितं। ततः घर्मः इति सूत्रेण घृ धातोः मक् प्रत्ययः तस्य गुणः च निपातितः। सिद्धं रूपमेव अत्र उक्तं। घृ धातोर्मुग्गुणश्च निपात्यते इत्येव उक्तं। ततः ग्रीष्मः इति सूत्रं पठितं। ग्रसतेः निपातोऽयं नाम ग्रसधातोः मक् धातोः अकारस्य च ईकारादेशः अत्र निपात्यते। तदनन्तरं प्रथेः शिवन् सम्प्रसारणं च। प्रथधातोः शिवन् इति प्रत्ययः भवति। धातोः सम्प्रसारणमपि भवति इति सूत्रस्य अर्थः दृष्टः। ततः अशुपृषिल्लटिकाणि खटिविषिभ्यः क्वन् इति अग्रिमं सूत्रमस्माभिः पठितं। तत्र अत्र अश इत्यादयः ये धातवः तेभ्यः क्वन् इति प्रत्ययः भवति। अश्वः, पृष्वः, पृष्वा, लट्वा, कण्वं, किण्वं, खट्वा, विश्वम् इत्यादीनि उदाहरणानि अत्र दृष्टानि। तथा इण्षीभ्यां वन् इति अग्रिमं सूत्रं पठितं।
तत्र इण अपि च शी आभ्यां धातुभ्यां वन् इति प्रत्ययः भवति। तत्र एवः इति रूपं साधितम्। असत्त्वे तु एव इति निपातनमपि भवति इत्युक्तं। शेवं लाञ्छनं पुंसाम् इति शेवम् इत्यपि उदाहरणान्तरम् अत्र दृष्टं। ततः अग्रिमसूत्रद्वारा तत्र वन् प्रत्ययान्ताः केचन शब्दाः निपातिताः। सूत्रं सर्वनिघ्रिष्व ऋष्व लश्व शिवपद्व प्रह्वेष्वा अतन्त्रे इति अस्माभिः सूत्रं तत्र पठितम्। अकर्तर्यि एते निपात्यन्ते इति तत्र उक्तं। सर्वं ततश्च निघ्रिष्वः खुरः, ऋष्वः हिंस्रः, लश्वः नर्तकः, लिश्वः इति अन्ये केचन कथयन्ति। ततः शिवः, पद्वः, ततः प्रह्वः, ततः ईश्वः, ईश्वः इत्यादीनि उदाहरणानि दृष्टानि। अतन्त्रे किम् इति दलकृत्यं प्रस्तुवता सारकः इति उदाहरणद्वयमुक्तं। बाहुलकात् ह्रसतेः वनि ह्रस्वः इत्यपि शब्दः सिद्धः भवति इति तत्र उक्तं। तदनन्तरं शेव यह्व जिह्वा ग्रीवाप्वामीवाः एतेन सूत्रेण तत्र शेवादयः शब्दाः वन् प्रत्ययः निपातिताः। तत्र शेव इति अन्तोदात्तार्थम् इति उक्तं पूर्वेण सिद्धे। तत्र ततः यह्वः जिह्वा ग्रीवा आप्वा मीवा इति इमानि उदाहरणानि अत्र अस्माभिः साधितानि। एतेषाम् अर्थाः अपि दृष्टाः। ततश्च अग्रे सूत्रं पठितं गृभ्यो वः इति। वप्रत्ययः एभ्यः धातुभ्यः भवति। कर्वः कामः आखुश्च गर्वः शर्वः दर्वः इमानि अन्यानि च उदाहरणानि तत्र अस्माभिः दृष्टानि। ततः अग्रे सूत्रं पठितं कनिन् यु ऋषि तक्षि राजि धन्वि द्युप्रतिदिवः इति। तत्र यु इत्यादिभ्यः धातुभ्यः कनिन् इति प्रत्ययः भवति। युवा वृषा तक्षा राजा धन्वा धन्व द्युवा प्रतिदिवा इमानि नकारान्तानां शब्दानां प्रथमविभक्तेः एकवचने उदाहरणानि मूले दृष्टानि। अत्र क्रमशः युवन् वृषन् तक्षन् राजन् धन्वन् द्युवन् प्रतिदिवन् इत्यादयः शब्दाः कनिन् प्रत्ययान्ताः अस्माभिः साधिताः इति एतावान् विषयः अस्माभिः गते पाठे पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। कनिन् युवृषि युमिश्रणे वृषुसेचने तक्षु तनूकरणे राजदीप्तौ धन्विगतौ द्यु अभिगमने द्युक्रीडादौ येषां समाहारद्वात् पञ्चमी एभ्यः कनिन् प्रत्ययः युवेति। बालस्तु स्यान्माणवको वयस्थस्तरुणो युवा इत्यमरः युवा स्यात् तरुणे श्रेष्ठे निसर्गबालशालिनी इति मेदिनी। वृषेति वृषधातोः कनिन् प्रत्ययः चित्रोपचित्रान्यग्रोधी द्रवन्ती शम्बरी वृषा इत्यमरः। तक्षेति तक्षूतनूकरणे इत्यस्मात् तत्र इकारः योजनीयः व्याख्यायां तत्यस्मात् इति जातमस्ति। अस्तु, तत्र ता इत्यपि वस्तुतः अतिरिक्तः एव जातः अस्ति। तत्यस्मात् तनुकरण तत्र प्रथमता शब्दः अपि अपसारणीयः। इत्यस्मात् कनिन् प्रत्ययः तक्षा तु वर्धकिस्त्वष्टा रथकारस्तु काष्ठतट् इत्यमरः। राजेति राजा प्रभु नृपे चन्द्रे यक्षे क्षत्रिय शक्रयोः इत्यमरः। धन्वेति समानो
मरुधन्वानो इत्यमरः इति एतावत् पर्यन्तं व्याख्याभागं च वयं गते पाठे पठितवन्तः। अयम् अस्माकं क्रमे उणादिप्रकरणस्य प्रथमपादस्य 11 पाठः प्रवृत्तः अभूत्। अधुना तावत् तत्र उणादिप्रकरणस्य प्रथमस्य पादस्य 12 पाठः आरब्धः भवति। चिन्तयामः यत् अयम् अन्तिमः पाठः कदाचित् स्यात्। अस्तु, अग्रिमं सूत्रं पठनीयमस्ति। मूले व्याख्यायां च सूत्रं दृश्यते। सप्यशूभ्यां तुट् च इति अस्ति। सप्यशूभ्याम् इति पञ्चम्यन्तं भवति, तुट् इति प्रथमान्तं भवति, च इति अव्ययं भवति। तत्र सपिश्च अशुश्च सप्यशुवौ ताभ्यां सप्यशूभ्यां व्याख्याता कथयति। शपसमवाये अशूव्याप्तौ आभ्यां कनिन् प्रत्ययः तुडागमश्च कनिन् योवृषि इति गतसूत्रात् कनिन् इति अनुवर्तते। सम्यक्। किं साध्यते? 7, 8 इति साध्यते। पश्यन्तु, संख्यावाचकशब्दद्वयं खलु इदं। 7, 8 इति रूपमिति कथयति। तत्र सप् धातोः नाम शप् इति अस्ति, सः शोपदेशः भवति। अतः तत्र सप् धातोः कनिन् तस्य अन् अवशिष्यते। प्रत्ययस्य तुडागमः सप् त् अन् सप्तन्। ततः षड्बिहुलुक् इत्यादि व्यवस्थां वयं जानीमः। षणान्ता षड्बिहुलुक् सप्त नित्यबहुवचनान्तम् इदं भवति। 8 अत्र अश इति धातोः तत्र कनिन् प्रत्ययः तुडागमः अश्, तत्र तन्। ततः व्रश्च सृज् मृज् इत्यादि सूत्रद्वारा सकारस्य षकारः ष्टुत्वेन तकारस्य टकारः अष्टन् अष्ट इति रूपं भवति नित्यबहुवचनान्ततया। अष्टन आविभक्तौ इत्यादिकम् अपि पठितं। तर्हि पक्षे अष्टौ इत्यादीनि अपि रूपाणि अत्र द्रष्टव्यानि भवन्ति। एतावानेव विशेषाः अस्मिन् सूत्रे भवति। अग्रे पश्यामः। नञ्जहातेः इत्यस्ति। तत्र नै इति सप्तमी विभक्तेः एकवचनं भवति। जहातेः इति तु तत्र पञ्चमी विभक्तेः एकवचनान्तं भवति। तत्र हा धातोः ष्टिपानिर्देशः कृतः वर्तते। कनिन् इति प्रत्ययः कनिन् यूऋषि इत्यतः अनुवर्तते। व्याख्याता सूत्रार्थं कथयति। नै उपपदे ओहाक् त्यागे इत्यस्मात् कनिन् प्रत्ययः इति। कनिन्यातो लोपः, नाम कनिनि आतः लोपः भवति। सम्यक्। किं साध्यते? अहः एवं खलु। तर्हि हा कनिन् हा अन् अलोपः हा इत्यत्र, परन्तु नै इति उपपदमपि तस्य नयः च न लोपो नयः इत्यनेन नकारस्य लोपः इत्यपि। अतः अ हा अन्, हा इति धातोः आलोपः। अ ह् अन् अहन् अह अहनि अह्नानि इत्यादीनि रूपाणि भवन्ति। तानि अस्माभिः शब्दाधिकारप्रकरणे सुष्ठु ज्ञातानि सन्ति। ततः अग्रिमं सूत्रम् अधुना वयं पठामः। अग्रिमम् अन्तिमं च सूत्रम् अस्य प्रथमस्य पादस्य पठ्यते। व्याख्याता इङ्गितं करोति। श्वन्नुक्षन् पूषन् प्लीहन् इति।
समग्रं सूत्रं पठामः। श्वन्नुक्षन् पूषन् प्लीहन् क्लेदन् स्नेहन् मूर्धन् मज्जन्नर्यमन् विश्वप्सन् परिज्मन् मातरिश्वन् मघवन्निधि इति प्रकृतसूत्रे तत्र पदद्वयं भाति। इति द्वितीयं पदं पृथक् पदं वर्तते। प्रथमस्य विग्रहः द्रष्टव्यः। श्वञ्च उक्षञ्च पूषञ्च प्लीहञ्च क्लेदञ्च स्नेहञ्च मूर्धञ्च मज्जञ्च अर्यमञ्च विश्वप्सञ्च परिज्मञ्च मातरिश्वञ्च मघवञ्च प्रायः 13 वर्तन्ते वा इति भाति। येषां समाहारद्वन्द्वः भवति, अतः एकवचनमेव अत्र भवति। एते इति अत्र अव्ययं भवति। एते शब्दाः अत्र कनिन् प्रत्ययान्ताः निपात्यन्ते। तर्हि प्रतिशब्दं कस्मात् धातोः कनिन् प्रत्ययः भवति इति व्याख्याता तत्र कथयन्नस्ति। कथयति टु ओष्वि गतिवृद्ध्योः इति प्रायः श्वन् इत्यत्र, प्रायः न तत्रैव। उक्षसेचने इति उक्षन् इत्यत्र, पूषवृद्धौ इति पूषन् इत्यत्र, प्लिहगतौ इति प्लीहन् इत्यत्र, क्लिदु आर्द्रीभावे इति क्लेदन् इत्यत्र, श्निः प्रीतौ इति स्नेहन् इत्यत्र, मुहवैचित्ये इति मूर्धन् इत्यत्र, टुमस्जौ शुद्धौ इति मज्जन् इत्यत्र, माङ्माने अर्यपूर्वः न अर्यपूर्वः माङ्माने इति धातुः अर्यमन् इत्यत्र, प्सा भक्षणे विश्वपूर्वः नाम विश्व उपपदात् प्सा धातोः कनिन् प्रत्ययः विश्वप्सन् इत्यत्र, ततः जनि प्रादुर्भावे परिपूर्वः क्व परिज्मन् इत्यत्र, तथा टुओष्वि गतिवृद्ध्योः अयं पुनः धातुः आगतः। टुओष्वि गतिवृद्ध्योः इति प्रायः मातरिश्वन् इत्यत्र। ततः कथयति महपूजायाम् इति मघवन् इत्यत्र। एते कनिन् प्रत्ययान्ताः निपात्यन्ते इत्यर्थः। सम्यक् इति व्याख्यातर उक्तं सत्यं, मूले अपि उक्तम् एते 13 कनिन् प्रत्ययान्ताः निपात्यन्ते इति। तर्हि क्रमशः अत्र उदाहरणचर्चा अपि क्रियमाणा अस्ति। यथा प्रथमः श्वयति इति श्वा, अत्र श्वन् इति प्रत्ययः भवति खलु, तत्र व्याख्याता कथयति श्वेति इकारलोपो निपात्यते, नाम तत्र धातुः भवति टुओष्वि, श्वि इति इकारान्तः सः धातुः, अतः श्वि धातुः कनिन् तत्र इकारस्य लोपः निपात्यते, श्व अन् श्वन् इति जायते इति भावः। शुनको भषकः वास्, शुनको भषकः श्वास्यादित्यमरः अमरकोशे, एवं तत्र पर्यायशब्दाः दृश्यन्ते। उक्षा इति अस्ति, कः तत्र धातुः उक्तः इति चेत् उक्षसेचने उक्षसेचने इति कनिनि उक्षन् इति भवति। सम्यक् व्याख्याता कथयति उक्षा भद्रो बलीवर्धः इत्यमरः। सम्यक् पूषा इत्यत्र धातुः पूषवृद्धौ, तत्र पूषधातुः कनिनि पूषन् इति भवति। पूषा इति पूषापूषाणो पूषाणः, उक्षा उक्षाणो उक्षाणः, श्वा श्वानो श्वानः इत्यादीनि रूपाणि भवन्ति खलु। श्वन् शब्दे सम्प्रसारणम् अवधेयम्। अस्तु, उक्षा इत्यत्र कथयति व्याख्याता उक्तवान्, पूषा इत्यत्र कथयति शौच इति उपधः दीर्घः, तत् अस्माभिः पूर्वं पठितं वर्तते इन्हन् पूषारिमणांशौ इत्यादिषु। एवं खलु। पूषणो इत्यादौ तु इन्हन् इति नियमान् न दीर्घः। सम्यक् सम्यक् तत्सर्वं पूर्वं विचारितमस्ति। अग्रे वदति विकर्तनार्कमार्तण्डमिहिरारुणपूषण एवम् इत्यमरः, अमरकोशे एवमत्र उक्तं वर्तते।
सम्यक्। प्लिहगतौ व्याख्याता कथयति, मूलेपि उक्तवान् खलु, प्लिहगतौ कथयति अस्मात् कनि प्रत्यय, कनि अर्थात् कनिन् प्रत्यय उपधायाः इकारस्य दीर्घ इत्यर्थः। किं साध्यते? इकारस्य दीर्घत्वमिति मूलेपि उक्तं। साध्यते किं? प्लेहतीति प्लीहा कुक्षिव्याधिः नाम उदरव्याधिः कश्चन एषः भवति इति खलु। इकारस्य तत्र गुणः न भवति, अपि तु दीर्घः एकारः आगच्छति इति भावः। अतः प्लेहा वा प्लीहा वा? तत्र प्लीहन् एवमेव, तर्हि मूले एव अत्र दोषः जातः अस्ति इति भाति। प्लेहतीति मूले किमुक्तं? प्लेहतीति प्लीहा, क्षन्तव्य, मया प्लेहतीति दृष्ट्वैव प्लेहा इति भ्रमितं, तथा नास्ति। प्लेहति इति प्लीहा। तर्हि इकारस्य दीर्घः नाम ईकारः भवति, एकारः न। अतः प्लीहा कुक्षिव्याधिः। प्लीहा, प्लीहानो, प्लीहानः इत्यादीनि रूपाणि स्युः। प्लीहन् इति अत्र शब्दः भवति अतः कृत्वा, निपातितः खलु। व्याख्याता कथयति, अन्त्रं पुरी तत् गुल्मस्तु प्लीहा पुंस्यथ वस्नसा इत्यमरः इति। अग्रे तत्र मूर्धेति, मूले मूर्धा इति चेत् अग्रे उक्तं, ततः पूर्वम् अन्येपि शब्दाः उच्यमानाः सन्ति। प्लीहन् एतस्मात् अग्रे क्लेदन् इति श्रूयते खलु, तत्र धातुः कः? क्लिदु आर्द्रीभावे, ततः कनिन् भवति। कनिनि, कनिनः अन् इति अवशिष्यते। क्लिद्यति क्लेदा नैव, क्लिदु आर्द्रीभावे इत्युक्तवान्, ततः क्लिद्यति क्लेदा नाम रूपं किं साधितं? क्लेदा चन्द्रः इति अर्थः भवति इति भावः। सम्यक्। तर्हि कनिन् यः वर्तते सः तु कित् भवति? तर्हि प्रकृते निपातनवशादेव गुणः अपि ज्ञेयः, अन्यथा कित्वात् गुणाभावः स्यात् खलु, लघुपदगुणः इति भावः। अतः क्लेदन् इति भवति। अतः क्लेदा, क्लेदानो, क्लेदानः इत्यादीनि रूपाणि भवन्ति। अत्र चन्द्रः इति अर्थः भवति। अग्रे स्नेहन् इत्यपि अस्ति खलु, तत्र शृणिः प्रीतौ, शृणिः धातुः शोपदेशः, स्नेह इति तस्य अवशिष्यते। ततः तत्र स्नेहधातोः कनिनि, स्नेह अन्, गुणः धातोः अपि निपात्यते। स्निह्यतेर्गुणः इति कथयति मूले, अर्थात् निपात्यते। स्निह्यति स्नेह, सुहृच्चन्द्रश्च, सुहृदः अपि पर्यायशब्दः अयं चन्द्रस्यापि भवति। स्नेहः, स्नेहानो, स्नेहानः इत्यादीनि रूपाणि अत्र ज्ञातव्यानि। ततः अग्रे शब्दः दृश्यते स्नेह मूर्धन् इति खलु। मुह्यन्ति अस्मिन् नाहते मूर्धा, अस्मिन् आघाते कृते सति मुह्यन्ति इति व्युत्पत्तिः उच्यते। व्याख्याता अपि अत्र कथयति मूर्धा। तर्हि प्रकृते किं किं निपात्यते इति मूले पश्यन्तु। आदौ मुहेः उपधायाः दीर्घः, मुह धातुः खलु, कनिन्, मुह अन्, दीर्घः, धोन्तादेशः रमागमश्च, रम्मित्वात् अन्त्यात् अचः परतः तिष्ठति। अतः मूर्ध् अन्, मूर्धन् इति शब्दः अत्र जायते। मूर्धा, मूर्धानो, मूर्धानः इत्यादीनि रूपाणि भवन्ति। व्याख्याता कथयति मूर्धान्ना मस्तको स्त्रियामित्यमरः। मज्जेति, तत्र मज्ज इत्यत्र तु मस्जो शुद्धौ, मस्ज इति धातुः भवति खलु। तत्र मस्ज इत्यस्मात् कनिनि मज्जन् इति शब्दः
सिद्धः भवति। तत्र प्रकृतसूत्रेण निपात्यते कनिन् प्रत्ययः मस्ज अन् सकारस्य जष्ट्वेन जलाञ्जर्चषि इत्यनेन जकारः भवति। मज्ज अन् मज्जन् इति जायते। व्याख्याता कथयति मज्जन् शब्दस्य नकारान्तत्वेऽपि स्त्रीत्वविवक्षायां टाप् अपि अभ्युपेयते। मूले किमुक्तं? मज्जति अस्थिषु मज्जा अस्थिसारः इति खलु। नान्तत् किमुक्तवान्? मज्जन् शब्दस्य नान्तत्वे अपि स्त्रीत्वविवक्षायां टाप् अपि अभ्युपेयते। तथा चेत् टाप् चेत् तर्हि तु तद् डावुहाव्यामन्यत्र स्याम् इति वा? मज्जन् इत्येतस्य प्रकृते नान्तत्वात् तु टापः प्रवृत्तिः न स्यात्। निपातनवशादेव वक्तव्या चेत् सः भिन्नः विषयः। अग्रे कथयति व्याख्याता सारो मज्जा नरी त्वक् स्त्री इत्यमरः। मज्जा अस्थिसारः इत्युक्तम्। सम्यक्। अग्रे तत्र उक्तं खलु मां माने अर्यपूर्वः क्व अर्यमन् इत्यत्र। तदेव व्याख्याता अपि कथयति अर्यमेति। मूले पश्यामश्चेत् अर्यपूर्वो मां तर्हि अर्यमा अन् आलोपः अपि द्रष्टव्यः निपातनादेव अर्यमन् इति सिद्धं भवति। व्याख्याता कथयति अर्यमेति। अर्यमा तु पुमान् सूर्ये पितृदेवान्तरेऽपि च इति मेदिनी पुनरपि कथयति सूरसूर्यार्यमादित्यद्वादशात्मदिवाकराः इत्यमरः। सम्यक्। तर्हि अर्यमन् इति शब्दानन्तरं विश्वप्सन् इति वर्तते खलु। तर्हि तत्र किमुक्तं? पूर्वं नाम प्सा भक्षणे विश्वपूर्वः भवति इति भावः। तदेव मूले कथयति विश्वं प्साति विश्वप्सा अग्निः। तर्हि विश्वप्सा कनिन् विश्वप्सा अन् आलोपः विश्वप्स् अन् विश्वप्सन् इति शब्दः भवति। विश्वप्सा विश्वप्सानौ विश्वप्सानः इत्यादीनि रूपाणि स्युः इति चिन्तयामि। सर्वं भक्षयति। सा भक्षणे अस्ति खलु, अतः सः अग्निः इति भवति। अग्रे सूत्रे शब्दः दृश्यते परिज्मन् इति। तदेव व्याख्याता अपि कथयति परिज्मेत्यत्र प्रक्रियामाः जनेरुपधालोपः। तत्र जनी प्रादुर्भावे इति धातुः परिपूर्वकः खलु प्रयुज्यते। कथयति जनेरुपधालोपः मश्चान्तादेशः। तर्हि परिजन् उपधालोपः नाम अकारस्य लोपः परिज्न मश्चान्तादेशः परिज्म कनिन् प्रत्यये परिज्मन् इति शब्दः जायते। अतः धातुः तत्र परिज्मा इति शब्दः प्रथमविभक्तेः एकवचने अत्र अवगन्तव्यः। परिज्मा परिज्मानो परिज्मानः। व्याख्यात्र उक्तं जनेरुदालोप इत्यादि अस्तु। अग्रे शब्दः वर्तते मातरिष्वन् इति सूत्रे। व्याख्याता कथयति मातरिष्वेति। मूले पश्यामश्चेत् तत्र धातुः कः? तदेव प्रायः तत्र वस्तु धातुस्तु टोष्वि वृद्धि गतिवृद्ध्यो इत्येव, परन्तु तत्र मातर इति निपात्यते मातृपूर्वकत्वात् इति स्यात् इति चिन्तयामः। पश्यामः। मातरि अन्तरिक्षे श्वयति इति मातरिष्वा। सम्यक्। अस्तु अस्तु। तदेव मातरि इति सप्तम्याः अलुकु। मातृशब्दस्य सप्तमीविभक्तेः एकवचनं। व्याख्याता कथयति सप्तम्याः अलुकु निपातनात्। तर्हि मातरि श्वी धातोः कनिन् प्रत्ययः मातरिष्वि अन् इकारलोपः मातरिष्वन् इति शब्दः जायते। मातरिष्वन् इत्येतस्य मातरिष्वा मातरिष्वानो मातरिष्वानः इत्यादीनि रूपाणि भवन्ति। तदेव मूले अपि उक्तवान् धातोरिकारलोपः इति। व्याख्याता कथयति
श्वसनः स्पर्शनो वायुः मातरिश्वा सद्गतिः सदा गतिः इत्यमरः। सम्यक्। अमरकोशे तर्हि तदेव न वायोः इदम् अयं पर्यायशब्दः भवति इति भावः। अन्तरिक्षस्यापि इदम् अयं पर्यायशब्दः भवति। उक्तवान् खलु मे तत्र अमरस्य वाक्यम् उक्तवान् खलु व्याख्याता श्वसनः स्पर्शनो वायुः मातरिश्वा सदा गतिः इति। अस्तु। मघवन् शब्दः यद्यपि अस्माभिः मघवा बहुलम् इति सूत्रपठनवेलायां शब्दाधिकारे एषः सर्वो विचारः विहितः अस्ति, तथापि प्रकृतिक्रमानुरोधेन विचारयामः। कथितं मघवन् शब्दे प्रक्रियामाः हस्य घ इति नाम मूले उक्तवान् खलु मः पूजायां कनिन् मः अन् हस्य घः उगागमश्च मघ् अन् उगागमः कित्वात् अन्तावयवः मघ्व अन् मघवन्। ततः मघवा मघवानो मघवान इत्यादीनि रूपाणि भवन्ति इति पूर्वमपि अस्माभिः साधितं। मूले उक्तवान् मघवा इन्द्रः, व्याख्याता कथयति इन्द्रो मरुत्वान् मघवा विडौजाः पाकशासनः इत्यमरः। सम्यक् इति कोशवाक्यमपि प्रदत्तम्। इत्युणादिषु प्रथमः पादः, मूलेपि उक्तम् इत्युणादिषु प्रथमः पादः सम्पन्नः। एवञ्च आहत्य तत्र अस्माभिः प्रकृते 750 सूत्राणि पठितानि। अस्तु। एवञ्च प्रथमः पादः उणादिप्रकरणस्य अत्र सम्पन्नः अभूत्। तत्र अग्रिमस्य पादस्य आरम्भं वयम् अग्रिमे पाठे करिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलम्। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्युणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे उणादिप्रकरणस्य प्रथम एष पादः अन्तिमः 12 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।